नेत्राजिन्याः केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकृष्णाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः निरुद्धाय नमः पुरुषोत्तमाय नमः रसोक्षताय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमः ओम उत्तिष्ठन्तमोर्विशाचाः यतेऽहं बालकाः यतेषां विरोधेन ब्रह्मकर्मसमारभेत ओम भोः ओम भुवः ओम स्वः ओम महः ओम जनः ओम तपः ओम सत्यं ओम दक्षवज्रवरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ज्योतिरसंतं ब्रह्मभूर्भुवस्सुरम् श्री भगवताग्नेय भगवद्गीतार्थं सवे शोभने द्वितीय मुहूर्ते श्री महाविष्णुराग्नेय प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय प्राक्ते श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरुः दक्षिणदिग्भागे श्रीधरस्य वैदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानं व्यावहारिक चान्द्रमानेन श्रीप्लवनामसंवत्सरे शुभपक्षे शुभदितो शुभवासरे शुभनक्षत्र शुभयोगप्रकरण एवं गुणविशेषविशिष्टायाम् अस्यां शुभदितो श्रीमानस्य गोत्रस्नान्दस्य दहकुल श्रीमानस्य गोत्रस्नान्दस्य गौतमसुवर्तस्य गोपालाचरणं सत्यवतिनन्दस्य यामिनीनन्दस्य धामिनीनन्दस्य सहकुटुम्बानां गौतमसुवर्तस्य अनिरामाचरणस्य लक्ष्मीनरसिंहानन्दस्य सहकुटुम्बानां गौतमसुवर्तस्य कृष्णमाचरणं सूर्यमणिनन्दस्य ऐश्वर्यानन्दस्य हेमन्तानन्दस्य सहकुटुम्बानां ब्रह्मविशुवर्तस्य मध्यनन्दस्य कल्याणीनन्दस्य अक्षतलक्ष्मीनन्दस्य ऋतिकानन्दस्य सहकुटुम्बानां सनातनवर्तस्य अश्वाचार्यानन्दस्य लक्ष्मीबाईनन्दस्य सन्तोषकुमारानन्दस्य नवज्योतिनन्दस्य कार्तिकेयानन्दस्य भानुप्रियानन्दस्य स्वातिनन्दस्य सहकुटुम्बानां उपनैलभद्रस्य अशोक्यादानन्दस्य रूपायनन्दस्य कौशिकानन्दस्य सुरण्यादानन्दस्य सहकुटुम्बानां सुवर्णगोत्रस्य चन्द्रमूर्तिनन्दस्य वैशालीनन्दस्य सहकुटुम्बानां पालकैगोत्रस्य पालकुलगोत्रस्य वेंकटरमणानन्दस्य श्रीदेवीनन्दस्य साई मनस्विनन्दस्य साई मनोदानन्द सहकुटुम्बस्य नारायणानन्दस्य अन्नपूर्णानन्दस्य विशान्तनन्दस्य कृष्णनन्दस्य सहकुटुम्बानां पालकुलगोत्रस्य कृष्णारेड्डनन्दस्य उमानन्दस्य साईप्रतमरेड्डनन्दस्य सहकुटुम्बानां इरिगनगोत्रस्य शरत्चन्द्रारेड्डनन्दस्य सुप्रियानन्दस्य भगवान् दिग्नन्दस्य शोभानन्दस्य सहकुटुम्बानां शोभानन्दस्य सहकुटुम्बानां कुद्रनगोत्रस्य हर्षवर्धनरेड्डनन्दस्य मनेशानन्दस्य रेणुकानन्दस्य रेणुकानन्दस्य जयाश्रीनन्दस्य सहकुटुम्बानां इरिगनगोत्रस्य शरत्चन्द्रारेड्डनन्दस्य सुप्रियानन्दस्य भगवान् रेड्डी शोभानन्दस्य सहकुटुम्बानां कुद्रनगोत्रस्य हर्षवर्धनरेड्डनन्दस्य मनीजनमदेशस्य नरसिंहारेड्डनन्दस्य हिन्दुमतिनन्दस्य सहकुटुम्बानां साङ्केतगोत्रस्य श्रीधरनन्दस्य विजयलक्ष्मीनन्दस्य श्रीकान्तनन्दस्य अमूचानन्दस्य वर्णिकानन्दस्य श्रीनाथनन्दस्य स्रवन्तिनन्दस्य सहस्रनन्दस्य सहकुटुम्बानां कश्यपगोत्रस्य मुकेश जयसिंहनन्दस्य सोनिनन्दस्य विकासनन्दस्य अभिषेकनन्दस्य सहकुटुम्बानां चरुकुनगोत्रस्य महीपालरेड्डनन्दस्य मन्दुरानन्दस्य यशवन्तरेड्डनन्दस्य कवितानामधेयस्य सहकुटुम्बानां सौरसेनगोत्रस्य मनोचार्यनन्दस्य सुजातानन्दस्य कृष्णानन्दस्य बालाजी वेङ्कटनन्दस्य सहकुटुम्बानां धावड्डगोत्रस्य वेङ्कटरमणानन्दस्य लक्ष्मणानन्दस्य सहकुटुम्बानां अवनसवर्धस्य वंशीकृष्णानन्दस्य हिमदयनं सहकुटुम्बानां वैद्युतिमहर्षिगोत्रस्य विजयकुमारानन्दस्य कल्याणानन्दस्य विष्णुवर्णिकानन्दस्य युवान् सूर्यानन्दस्य सहकुटुम्बानां विभ्रचक्रवर्धस्य विकासानन्दस्य पावनीनन्दस्य लक्ष्मीश्रीनन्दस्य वैभवानन्दस्य सहकुटुम्बानां नक्षत्रगोत्रस्य भानुशङ्करनायडुनन्दस्य नायडुनन्दस्य रवि आनन्दनायडुनन्दस्य सहकुटुम्बानां
निगुडपालवद्रस्य मल्लेशनन्दस्य नागमणिनन्दस्य परमेश्वरनन्दस्य साहित्यानन्दस्य माधवनन्दस्य सहकुटुम्बानां विपल्लभद्रस्य नागवेङ्कटसन्दीपनन्दस्य मौनिकानन्दस्य ज्ञानजितेन्द्रानन्दस्य वेङ्कटरामनन्दस्य श्यामलानन्द सहकुटुम्बानां क्षणकुलवद्रस्य नरेशनन्दस्य नागराणीनन्दस्य मनीश्वरनन्दस्य सत्यज्ञानन्दस्य मन्यज्ञानन्दस्य मनमानन्द सहकुटुम्बानां वैडिपालवद्रस्य बाबूरामनन्दस्य शिवकुमारनन्दस्य कृष्णकिरणनन्दस्य युवान् सूर्यानन्दस्य कृष्णकिरणनन्दस्य अनेकानन्दस्य दीप्तिमाजनन्दस्य कियानन्दस्य दीप्तिमाजनन्दस्य कियानन्दस्य रोहितानन्द सहकुटुम्बानां भस्मनीलपात्रस्य सत्यनारायणस्य चन्द्रकलानन्दस्य नवीनकुमारानन्दस्य सुनीतानन्दस्य सहस्रानन्दस्य लक्ष्मीकानन्दस्य सहकुटुम्बानां यादवप्रभद्रस्य मोहन रेड्डिनन्दस्य वाणिनन्दस्य ऋषिकेश रेड्डिनन्दस्य सहकुटुम्बानां तिरुमलवद्रस्य वेणुगोपाल रेड्डिनन्दस्य उमादेवीनन्दस्य हर्षवर्धन रेड्डिनन्दस्य हरिवर्धन रेड्डिनन्दस्य सहकुटुम्बानां पद्मनीलभद्रस्य शिवप्रसादनन्दस्य स्वातीनन्दस्य सौर्यतेजानन्दस्य सुब्बारावनन्दस्य वेङ्कटरमणानन्दस्य सहकुटुम्बानां भारद्वाजवद्रस्य फणिरानन्दस्य शेषानन्दस्य वेङ्कटश्रीकान्तनन्दस्य सहकुटुम्बानां कौण्डिन्यवद्रस्य नरेन्द्रगौडनन्दस्य अनितानन्दस्य शशिधरगौडनन्दस्य सतीशगौडनन्दस्य आदित्यगौडनन्दस्य कृतिकानन्दस्य विनयकुमारगौडनन्दस्य अवन्तिकानन्द सहकुटुम्बानां कौण्डिन्यवद्रस्य श्रीधरगौडनन्दस्य राधिकानन्दस्य सौम्यानन्दस्य विजयसाईगौडनन्दस्य श्राव्यानन्दस्य सहकुटुम्बानां कौण्डिन्यवद्रस्य नागभूषणगौडनन्दस्य स्वरूपनन्दस्य साईतेजगौडनन्दस्य सङ्गीतानन्दस्य सहकुटुम्बानां देवताभरणगोत्रस्य वेङ्कटरमणमूर्तिनन्दस्य अरुणानन्दस्य फल्गुनीनन्दस्य सहकुटुम्बानां ब्राह्मणगोत्रस्य सन्दीपनन्दस्य श्रावणनन्दस्य श्रेयांसाईनन्दस्य सहकुटुम्बानां भास्वरब्रह्मर्षिगोत्रस्य नागराजनन्दस्य श्रीलतानन्दस्य श्रीनाथनन्दस्य आकाङ्क्षानन्द सहकुटुम्बानां रविकुलगोत्रस्य चन्द्रमौळिनन्दस्य प्रफुल्लादेवीनन्दस्य पृथ्वीनन्दस्य सुष्मानन्दस्य निर्भयानन्द सहकुटुम्बानां नागस्य गोत्रस्य शान्तिस्वरूपपात्रानन्दस्य प्रभादिनन्दस्य अयानन्द सहकुटुम्बानां विजयकुलगोत्रस्य ईश्वररावणं सत्यवचनन्दस्य लोकेशनन्दस्य नन्दितानन्दस्य गुरुचरणनन्दस्य सहकुटुम्बानां गुरुचरणनन्दस्य मिहिरानन्दस्य किशोरानन्दस्य श्रीलतानन्दस्य निखिलानन्दस्य निखितानन्दस्य गान्धीनन्दस्य नीतिनन्दस्य निधिश्रीनन्द सहकुटुम्बानां मातृगोत्रस्य सूर्यनारायणमूर्तिनन्दस्य करुणाश्रीनन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य कनकराजनन्दस्य सीतानन्दस्य ऋत्विक्नन्दस्य साईरक्षितानन्दस्य सहकुटुम्बानां उप्पुनीलगोत्रस्य शिवशङ्कररेड्डिनन्दस्य ज्योत्स्नानन्दस्य साईशितानन्दस्य अभिनवनन्द सहकुटुम्बानां जिलकरगोत्रस्य पवनकुमारनन्दस्य पद्मावती किरण्मयनन्दस्य सान्विनन्द सहकुटुम्बानां वसिष्ठमहर्षिगोत्रस्य किरणकुमारनन्दस्य प्रियङ्कानन्दस्य इक्षितानन्दस्य जयरामुण्डं सहकुटुम्बानां दक्षिणमहामृगोत्रस्य शङ्करानन्दस्य लक्ष्मीदेवीनन्दस्य मनोहरनन्दस्य भावतेजानन्दस्य मिहिरानन्दस्य गौतमनन्दस्य सहकुटुम्बानां भारतीयसगोत्रस्य साम्बशिवदीपकनन्दस्य शैलजानन्दस्य श्राव्यानन्दस्य श्रुतिनन्दस्य प्रभादेवीनन्दस्य सहकुटुम्बानां वसिष्ठमहर्षिगोत्रस्य साई दिनेशनन्दस्य श्रावणीनन्दस्य श्रीहानन्दस्य सहकुटुम्बानां मार्कण्डेयऋषिगोत्रस्य राममोहन धवनन्दस्य रेणुकानन्दस्य साई प्रीक्षानन्दस्य प्रीतिनन्दस्य सहकुटुम्बानां मार्कण्डेयऋषिगोत्रस्य राममोहन धवनन्दस्य रेणुकानन्दस्य साई प्रीक्षानन्दस्य प्रीतिनन्दस्य सहकुटुम्बानां छन्दकुलगोत्र सन्तोषकुमार त्रिजितानन्दस्य वेङ्कटरमणं सहकुटुम्बानां गौतमगोत्रस्य पट्टाभिरामानन्दस्य माधवेनन्दस्य सहकुटुम्बानां भार्गवगोत्रस्य रविचन्द्रानन्दस्य रामानीलानन्दस्य सहकुटुम्बानां रामानीलानन्दस्य सहकुटुम्बानां आत्रेयगोत्रस्य हेमवंशनन्दस्य लक्ष्मीविजयानन्दस्य चन्द्रकुलगोत्रस्य सन्तोषकुमारनन्दस्य रजितानन्दस्य वेङ्कटरमणं सहकुटुम्बानां गौतमगोत्रस्य पट्टाभिरामानन्दस्य माधवेनन्दस्य सहकुटुम्बानां भार्गवगोत्रस्य रविचन्द्रानन्दस्य रामानीलानन्दस्य सहकुटुम्बानां आत्रेयगोत्रस्य हेमवंशनन्दस्य लक्ष्मीदिव्यानन्दस्य लक्ष्मीलक्ष्यानन्दस्य सहकुटुम्बानां नेवुरगोत्रस्य रवीन्द्रनाथ रेड्डिन सुभाषं निहालकरेड्डिनन्दस्य कार्तिकरेड्डिनन्दस्य रामसुब्बारेड्डिनन्दस्य नागलक्ष्मणन्दस्य सहकुटुम्बानां
कश्यपरिष्कृतस्य अनुशनं कश्यपरिष्कृतस्य अनुचरामि सविशनं सह कुटुम्बानां कश्यपरिष्कृतस्य प्रवीणकुमाराणि समानानि ऋत्विक्नानि समानासिनं सह कुटुम्बानां उत्तम मेडगोत्रस्य सरोजिनी भायनन्दस्य भाग्यानन्दस्य श्रीनिवासनन्दस्य कवितानां सिद्धार्थानं सहस्राणां सह कुटुम्बानां सोमराजगोत्रस्य इंदिरा भायनन्दस्य मोहन शिवकुमारानन्दस्य श्रुतिनान्दस्य अभिषेकनं सह कुटुम्बानां पुलिगोत्रस्य राजेन्द्रराजस्य निर्मलानन्दस्य नितीशनस्य प्रणीशनं सह कुटुम्बानां पुरसरगोत्रस्य अभिषेकनन्दस्य रेणुकानन्दस्य अदित्यनन्दस्य रेयांशनन्दस्य सह कुटुम्बानां भारतवर्गोत्रस्य दत्तशानन्दस्य अमानन्दस्य विनायकनं सह कुटुम्बानां मार्कण्डेयस्य श्रीकान्तनन्दस्य महेश्वरनन्दस्य अक्षत्रनन्दस्य आभूषणं सह कुटुम्बानां सूरगोत्रस्य विश्वनाथ प्रताप यादवनं सदनं श्रेयांशनन्दस्य विश्वनाथ प्रताप यादवनं सदननामदेशस्य श्रेयांश यादवनन्दस्य नितीक्षा यादवनं सह कुटुम्बानां पशुपतिगोत्रस्य अशोक कुमार नामस्य शारदा नामस्य हरीश नामस्य विक्टोरिया नामस्य दिया नामस्य स्निग्धा नामस्य सह कुटुम्बानां पाण्डवगोत्रस्य बालकृष्ण नामस्य मंजुला नामस्य नीरजा नामस्य देश नामस्य मेघसन देवांशं सह कुटुम्बानां वडगेश्वर सत्यवती नामस्य मणिकुमार नामस्य श्रीगौरी नामस्य निष्ठा नामस्य अजय नामस्य मणिकुमारं श्रीगौरी नामस्य निष्ठा नामस्य अजय नामस्य पार्थसारथी नामस्य रमेश स्वाति नामस्य श्रीराम नामस्य सह कुटुम्बानां गोदावरीगोत्रस्य दयानन्द नामस्य वरलक्ष्मी नामस्य बालचन्द्र नामस्य नागराज यादव नामस्य सह कुटुम्बानां गोलामालगोत्रस्य रोशन नामस्य इंद्र नामस्य अक्षिता नामस्य इष्टा नामस्य सह कुटुम्बानां कन्नगोलगोत्रस्य साई किरण नामस्य प्रतिभा नामस्य षण्मुखनन्दा नामस्य सह कुटुम्बानां कोशलगोत्रस्य नरसिंह नामस्य विजयलक्ष्मी नामस्य चन्द्रशेखर नामस्य लता नामस्य सह कुटुम्बानां कोशलगोत्रस्य तेजश्री नामस्य राजू नामस्य चन्द्रहासरी नामस्य सह कुटुम्बानां चन्द्रहासरी नामस्य पुनर्नवी नामधेयस्य सह कुटुम्बानां भारतवर्गोत्रस्य रतन बालरत्न विजयनामस्य अश्वता नामस्य कार्तिकेय नामस्य सह कुटुम्बानां जमदग्निगोत्रस्य शंकरराव नामस्य शोभा नामस्य शिवकुमार नामस्य राधिका नामस्य सौम्या नामस्य विजय साईगौड नामस्य श्राव्य नामस्य जमदग्निगोत्रस्य शंकरराव नामस्य शोभा नामस्य शिवकुमार नामस्य राधिका नामस्य गायत्री नामस्य महेश नामस्य श्रिया नामस्य सह कुटुम्बानां कौंडिन्यगोत्रस्य जयराम गौड नामस्य रानी नामस्य अरुण कुमार नामस्य निकिता नामस्य हर्षवर्धन नामस्य सह कुटुम्बानां चंद्रपालगोत्रस्य हरिप्रसाद जितेन्द्र प्रसाद विनीत प्रसाद सह कुटुम्बानां परशुरामगोत्रस्य जयकुमार नामस्य लतादेवी नामस्य रुद्र नामस्य आर्यनं सह कुटुम्बानां कौंडिन्यगोत्रस्य वासुगौड नामस्य काव्य नामस्य प्रणवी नामस्य यशस्विनं सह कुटुम्बानां महाराष्ट्रगोत्रस्य हनुमन्तराव नामस्य लक्ष्मी नामस्य पार्थ नामस्य स्वाति नामस्य रुक्मिणी नामस्य आदित्य नामस्य सह कुटुम्बानां सनातनगोत्रस्य रघुचारी नामस्य लावण्य नामस्य दीपक नामस्य पवन नामस्य चन्द्रशेखरं सह कुटुम्बानां सनातनगोत्रस्य लोकश्री नामस्य अरुण नामस्य बन्नला नामस्य जयम्मा नामस्य सह कुटुम्बानां पुनगनालगोत्रस्य कोटेश्वररामस्य देशकुमारी नामस्य वेंकटसाई नामस्य नामस्य सह कुटुम्बानां गार्गीगोत्रस्य संध्याराणी नामस्य हरि नामस्य भास्कर नामस्य सह कुटुम्बानां पालकैगोत्रस्य रूपादेवी नामस्य पालकैगोत्रस्य सोमय्य नामस्य रूपादेवी नामस्य सुरम्य नामस्य
लितेशानाम्यस्य लीनेशानां सहकुटुम्बानां शिवगोत्रस्य साईकिरणाम्यस्य हेमलतानाम्यस्य शैलजानाम्यस्य पद्मानां सहकुटुम्बानां मधुरपालगोत्रस्य सुधाकरजटिनां सर्वजनाम्यस्य श्रीकृष्णानाम्यस्य हरिदेव्यानां स्वरादेवीनां समयोगानाम्यस्य सहकुटुम्बानां टंगुटोरी गोत्रस्य वरुण कुमारीनं सुष्मान तन्यहानां मदन मोहन रेड्डिनाम्यस्य भूलक्ष्मी देवीनाम्यस्य सहकुटुम्बानां कौण्डिन्य गोत्रस्य धनचक्रनाम्यस्य राजेश्वरनाम्यस्य हर्षवर्धन गौडनाम्यस्य सहकुटुम्बानां हर्षवर्धन सहकुटुम्बस्य सिद्धार्थानन्दस्य प्रियदर्शिनाम्यस्य शोभाराणनाम्यस्य सहकुटुम्बानां मोदनोलवतस्य राम गोपाल रेड्डिनाम्यस्य श्रावणीनाम्यस्य गोवर्धन रेड्डिनाम्यस्य विजयलक्ष्मीनाम्यस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य वेणुगोपालाम्यस्य वाणीश्रीनाम्यस्य विनीतानाम्यस्य पृथ्वीशानाम्यस्य सहकुटुम्बानां कुमनोलवतस्य अच्युतरेड्डिनाम्यस्य पद्मनाम्यस्य राजेश्वरनाम्यस्य अमृतानां सहकुटुम्बानां हृदयगोत्रस्य रविशङ्करनाम्यस्य रजनीनाम्यस्य महेश्वरनाम्यस्य विजयलक्ष्मी सहकुटुम्बानां कृष्णगोत्रस्य विश्वनाथ रवीन्द्रनाम्यस्य निर्वाणानन्दस्य विजयनाम्यस्य सहकुटुम्बानां भारतगोत्रस्य मृणानन्दस्य निखिलानन्दस्य सहकुटुम्बानां काशीगोत्रस्य रामादेवीनां समाधानाम्यस्य शोभ्यरावणाम्यस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीहरिहर भास्कर पल्लं राजेशर्मानाम्यस्य मीनाक्षी देवीनाम्यस्य तेजश्रीनाम्यस्य सहकुटुम्बानां टङ्गुटोलगोत्रस्य संतोषरेड्डिनाम्यस्य शस्त्रीनाम्यस्य हंसिनीरेड्डिं रजतरेड्डिं सहकुटुम्बानां कौण्डिन्यगोत्रस्य वासन्तगौडनाम्यस्य साहित्यरत्नं दीपांशं दक्षिणं सावित्रीणां सहकुटुम्बानां मुरुगौलगोत्रस्य वीरप्रवीणरेड्डिं चैतन्यनाम्यस्य आरोष्टं निर्वाणां सहकुटुम्बानां शिवगोत्रस्य संतोषकुमारस्य स्टेल्लानाम्यस्य सूर्यकुमारनाम्यस्य कार्तिकेयनां सहकुटुम्बानां नागेन्द्रमहाश्वरस्य रंजित कुमारनाम्यस्य मनीषानाम्यस्य रेणुकानाम्यस्य धीरनाम्यस्य ध्रुवनाम्यस्य गौतमकुमारनां सहकुटुम्बानां गौतमगोत्रस्य हरिकुमारनाम्यस्य सौजन्यनाम्यस्य वेङ्कटनागरहितेशनाम्यस्य सहकुटुम्बानां सूर्यकुलगोत्रस्य राजेन्द्रनाम्यस्य सुरेखनाम्यस्य शिवरामकृष्णप्रसादनाम्यस्य बालाजीप्रसादनाम्यस्य कलावतीनाम्यस्य सहकुटुम्बानां धनञ्जयगोत्रस्य वीरवेङ्कटसत्यनारायणवर्मनाम्यस्य वालिनाम्यस्य शोभिवर्मनाम्यस्य लक्ष्मीचन्द्रदयानाम्यस्य ऋषीणां सहकुटुम्बानां अधिष्ठगोत्रस्य वेङ्कट सम्राजनाम्यस्य शिल्पनं दियानाम्यस्य अर्जुनं सहकुटुम्बानां श्रीवत्सगोत्रस्य जगन्मोहनरावनाम्यस्य भावनानाम्यस्य साई मानसनाम्यस्य हारतीनाम्यस्य सहकुटुम्बानां राजनाथगोत्रस्य श्रीकल्याणनाम्यस्य सुधाराणीनाम्यस्य श्रीवैष्णवीनां सहकुटुम्बानां रेणुगोत्रस्य अश्विनरेड्डिनाम्यस्य पावननाम्यस्य टीनारेड्डिनाम्यस्य रयंशरेड्डिनां सहकुटुम्बानां बीदरगोत्रस्य राकेशनाम्यस्य सहकुटुम्बानां कोनारगोत्रस्य दुर्गाप्रसादनाम्यस्य सुब्बलक्ष्मी सहकुटुम्बं यशवन्त वेङ्कट साईकुमारनाम्यस्य श्यामिका गौरीप्रियानाम्यस्य सहकुटुम्बानां शिवगोत्रस्य अग्निमित्रेण श्रुतिनाम्यस्य अर्जुन ज्ञानेश्वरनाम्यस्य रत्नमालानां सहकुटुम्बानां परिगोत्रस्य अरुणकुमारनाम्यस्य कवितानाम्यस्य गणाध्यनाम्यस्य गुणवर्धनां सहकुटुम्बानां परिगोत्रस्य अरुणकुमारनाम्यस्य सत्यसत्य स्वप्ननिर्देशनं सहकुटुम्बानां शैलकुलगोत्रस्य मोहन रेड्डिनाम्यस्य सीतानाम्यस्य श्रीलवनीत्राम्यस्य श्रीलक्ष्मणानां राजारेड्डिनां सहकुटुम्बानां सौन्दर्यगोत्रस्य रङ्गैगौडनाम्यस्य मंगमानां साईरामानां तुलसीनां सहकुटुम्बानां जनसत्यगोत्रस्य वेङ्कटगुरुशरं कार्तिकनाम्यस्य मधुरिमानाम्यस्य महालक्ष्मी साईतीर्थं श्रीनिवासराव श्रीनिवासरावनाम्यस्य सत्यवदनां सहकुटुम्बानां काप्रवेलगोत्रस्य राधेयनाम्यस्य अंजम्मानाम्यस्य कृष्णनाम्यस्य गंगावनाम्यस्य श्रीकान्तनाम्यस्य मुरळीनाम्यस्य ज्योत्स्नानाम्यस्य सहकुटुम्बानां बचिकामगोत्रस्य राधाकृष्णनाम्यस्य ममतानाम्यस्य दीपकनाम्यस्य वैशालीनाम्यस्य वेङ्कटरावनाम्यस्य लीलानाम्यस्य सहकुटुम्बानां
श्रीकान्तनामस्य मोदनामस्य श्रेयानामस्य मुकुन्दनामस्य नवराधानां जयब्रह्माणं कौण्डिन्यवतस्य श्रीनिवासराजनामस्य कृष्णकुमारनामस्य ऋषिकेशं श्रीलक्ष्मीनामस्य नवीननामस्य अभिज्ञाननामस्य जयब्रह्माणं देशलवतस्य चन्द्रशेखरनामस्य माधुरीनामस्य साई कृष्णनामस्य वज्रमानं जयब्रह्माणं पार्वतीकलवतस्य पुल्लयनामस्य हेमनाथनां सिद्धार्थसायचन्द्रनामस्य हार्गवेनामस्य चारुहासनामस्य सूर्यतेजानां जयब्रह्माणं कौण्डिन्यवतस्य श्रीधरगौणनामस्य राजितानामस्य हर्षवर्धननामस्य प्रणयनं जयब्रह्माणं गिरिजलवतस्य प्रभाकरनामस्य वनस्यनामस्य नाग ईश्वरनामस्य जयब्रह्माणं कौण्डिन्यमुनिगोत्रस्य नरसिंहानामस्य सुमित्रनामस्य लक्ष्मीपतिनामस्य गीतानामस्य वेदानामस्य राजानां जयब्रह्माणं पुलिवलवतस्य दुर्लभवेङ्कटेश्वरनामस्य वेङ्कटरत्ननामस्य रमेशं जयब्रह्माणं सनातनगोत्रस्य श्रीनिवासनामस्य पौर्णिमानामस्य राहुलनामस्य रम्यश्रीणां जयब्रह्माणं बलिसत्तगोत्रस्य वेङ्कटेश्वरनामस्य लक्ष्मीनामस्य वेङ्कटसायचैतन्यं जयब्रह्माणं मुराकलगोत्रस्य विजयकुमारनामस्य नागलक्ष्मीनामस्य संतोषकुमारनामस्य नवशनामस्य सान्वीनामस्य श्रेयानां साईकरणनामस्य राजेश्वरनां जयब्रह्माणं गुण्टकुलगोत्रस्य नागराजनामस्य कृष्णामेननामस्य विजयितनामस्य अक्षितनामस्य भ्रमराम्बनामस्य सहकुटुम्बानां गिरिराजलगोत्रस्य श्रीनिवासरावनामस्य धनलक्ष्मीनामस्य आदित्यनामस्य पार्थसारथिनामस्य सहकुटुम्बानां कौण्डिन्यसुभद्रस्य सुनीलनामस्य श्रीकलानामस्य धीरजनामस्य संजनानां जयब्रह्माणं प्रज्ञविश्वस्य विजयगोपालनामस्य लक्ष्मीकुमारनामस्य शरच्चन्द्रानामस्य लास्यानां सिद्धान्तचन्द्रानां जयब्रह्माणं विष्णुदेवस्य नागभूषणस्य वेदनामस्य वीरङ्गनामस्य सुमनश्रीनामस्य आश्रितनामस्य अनीशनामस्य आद्यामयांशं जयब्रह्माणं वैभवगोत्रस्य कुमारबाबुनामस्य प्रशान्तिनामस्य जयकुमारनामस्य वेङ्कटरमणानामस्य आनन्दमानं जयब्रह्माणं संगमगोत्रस्य मधुसूदननामस्य पद्मावतीनामस्य हरिप्रसादनामस्य मन्दिरानामस्य गगनानामस्य चन्द्राय प्रकाशं ज्योतं तेनं देवीशानं जयब्रह्माणं पैडिपार्वतस्य अमरेन्द्ररेड्डिनामस्य लिङ्गारेड्डिनामस्य वसुमतीनामस्य विजयभास्करेड्डिनामस्य हरिप्रियानामस्य तन्वीरेड्डिनामस्य मन्वीरेड्डिनं जयब्रह्माणं विजयचक्रवर्तस्य किरणकुमारनामस्य माधवेनामस्य चिन्मयादित्यनामस्य लिङ्गानामस्य सुभद्राणां जयब्रह्माणं भार्गवगोत्रस्य लिंगम नामस्य लावण्यनामस्य संजनानामस्य मणिहासं जयब्रह्माणं चण्डीश्वरगोत्रस्य विवेकानन्दनामस्य लीलावतीनामस्य विक्रान्तनामस्य पद्मिनीनामस्य मास्विनामस्य हर्षीलं जयब्रह्माणं वैनोलगोत्रस्य माधवीनां जयब्रह्माणं तराडिगोत्रस्य शेखरनामस्य तललितनामस्य दीक्षानामस्य जयब्रह्माणं कपिलमहर्षिगोत्रस्य राजेश्वरनामस्य पुष्पनामस्य अभिषेकनामस्य श्रुतिप्रियनं जयब्रह्माणं आत्रेयगोत्रस्य वेङ्कटगोपाल कृष्णमूर्तिं सत्यपालनागसुन्दरनामस्य वेङ्कटसूर्यचितनामस्य बालनामस्य लीलाहरिप्रियनं जयब्रह्माणं मार्कण्डेयगोत्रस्य श्रीनिवासनामस्य मालतीनामस्य लक्ष्मीकानामस्य नितीशनामस्य ऋतिकानं जयब्रह्माणं भार्गवगोत्रस्य वंशीकृष्णानामस्य ललितानां जयब्रह्माणं पट्टाभि काशपतिगोत्रस्य पट्टाभिरामारावनामस्य बालसरस्वतीनामस्य रविकुमारनामस्य लक्ष्मीनामस्य आदित्यरामं जयब्रह्माणं देशलगोत्रस्य नरसय्यानामस्य ललितानामस्य वरुणकुमारं तरुणनामस्य मन्दराणां जयब्रह्माणं अक्षितलगोत्रस्य सुब्रह्मण्यनामस्य पल्लवानामस्य नम्रश्रीनामस्य सायचन्द्रनां जयब्रह्माणं विनायकलगोत्रस्य श्रीनिवासनामस्य दिव्यानन्द वरुणतेनां जयब्रह्माणं चण्डीश्वरगोत्रस्य अशोकनामस्य प्रेमलतानामस्य राहुलनामस्य राकेशनामस्य रामनामस्य निर्मलाकुमारनामस्य दिवाकरनामस्य ललितानामस्य सहकुटुम्बानां बसवेश्वरगोत्रस्य रमेशकुमारनामस्य दिवाकरं सहितं जयब्रह्माणं बसवेश्वरगोत्रस्य रमेशकुमारनामस्य सुवर्णानामस्य कार्तिकनामस्य जयब्रह्माणं तमिलगोत्रस्य कृष्णनामस्य निर्मलानामस्य शिवानामस्य जयब्रह्माणं मातृगोत्रस्य आदित्यनामस्य निहारिकानामस्य जयब्रह्माणं निहारिकानामस्य सहकुटुम्बानां जयगोलगोत्रस्य श्रीधररेड्डिनामस्य प्रसन्नलक्ष्मीनामस्य सन्तोषरेड्डिनामस्य जयेशरेड्डिनं जयब्रह्मदेवगोत्रस्य महेन्द्रनामस्य कुमारानन्तरं स्नेहानामस्य साईशरणामस्य अमृतामस्य मल्लिकार्जुनामस्य पद्मानामस्य सहकुटुम्बानां कौशिक गोत्रस्य अलोक कुमार संगीत कुमार हेमानंद
देवांशनं सहगुणं देवच्छपत्रस्य सूर्यकुमारं शशानामिष महादेवं सन्दीपनं सहगुणमानं जनार्दनमात्रस्य बालयन् जनाभवनमिस्य आनन्दरामि सौजनं सनस्वरत्नं अमृतश्रीलक्ष्मणं सहगुणमानं आर्यकुमारं गोत्रस्य वेङ्कटस्वामिनं च पद्मावतिनं च नित्यश्रीनं च आदित्यनं च निरञ्जमनं च यङ्कप्पनं सहगुणमानम् आन्तरजीवत्रस्य रतनं च राजेश्वरं सहगुणमानं नक्षत्रगोत्रस्य नरसिंहरावणं च स्वप्नं च लक्ष्मीकान्तं च हेमन्तं च लक्ष्मीनं च साईशरदनं च सहगुणमानं च नाथगोत्रस्य बालयनां च जनाभवनं च बालयनां च जनाभवनं च आनन्दरामि च सौजन्यानां च तनुश्री वेण्डिरेकलगोत्रस्य वेङ्कटरेड्डिनं च श्रीदेविनं च वन्वितानं सहगुणमानं मेचलगोत्रस्य राघवेश्वररावनं च रमादेविनं च रविकृष्णनं च दयादेविनं च धन्विनागसहस्रिनं च सहगुणमानं गण्डिचक्रगोत्रस्य वेणुमाधवनं च मोहिनीचन्द्रनं च नित्यसहस्रिनं च जयत्रसहस्रिनं सहगुणमानं आन्ध्रजीवतस्य श्रीनिवासनं च मन्दिरानं साईकृष्णनं सक्रियानं सहगुणमानं कशपरिशोधस्य निखिलनं च अनुषानं च सहगुणमानं पालकडगोत्रस्य महेन्द्ररेड्डं च गीतानं च शशिकरेड्डं सहगुणं चन्द्रोज्योतिरस्य रवीनां च राधिकानां च अविनाष्टां च वीरस्वामिनं च लक्ष्मणं सहगुणं शिवगोत्रस्य शङ्करराजानां च शैलधनां च ओङ्कारां च शिवायनं सहगुणमानं पुणिकरगोत्रस्य वेङ्कटनारायणानां च सत्यसावित्रिनं च यतिराजनां च श्रीनिवासनां च यतिराज श्रीनिवासनां च मोहिनीं सहगुणमानं ऐडिपालगोत्रस्य कोट वीरवेङ्कट सत्यनारायण च श्रीलक्ष्मणं च साई दुर्गा प्रसाद वेंकट तेजनं सहगुणमानं मार्कण्डेयस्य वीर वेंकट वरप्रसादानंद नाग जगदीश्वरीनां च लावण्यानां च सत्यवतीनां च सहगुणमानं गार्गे गोत्रस्य रामारावणां च मावतीनां च जयेशां च अचरणां च हरीष्टां च स्वातीनामधेयस्य मनस्विनां च हिरण्यं श्रीनिधनं दिनेशं सहगुणमानं पद्मिनीगोत्रस्य अरुणकुमारं च हारिकानां च सरोजदेवनं च सहगुणमानं वरलक्ष्मीगोत्रस्य गङ्गाधररावणां च सन्तकुमारं देवी समीचनं सहगुणमानं कौण्डिन्यमहाऋषिगोत्रस्य अमरनाथनां च नीलिमानां च नित्यानां च नित्यज्ञानं सहगुणमानं काश्मीरगोत्रस्य लक्ष्मीकुमारिणां च सत्येष्टां च दुर्गारहितां सहगुणमानं तोमरगोत्रस्य बालाजनां च रजितानां च अक्षितानां च गायत्र्याणां सहगुणमानं मार्कण्डेयगोत्रस्य महेश्वरानां च श्रीलतानां च रोहितनां च सहगुणमानं वसुबलगोत्रस्य विश्वनाथनां च स्वरूपानां च मनोप्रेमानां च स्वप्नानां च नागचन्द्राणां च नितिनकुमाराणां च सहगुणमानं चिरकुमारगोत्रस्य वेङ्कटरेड्डां च मनुजानां च विनयरेड्डां च निखिलानां च विकासरेड्डां सहगुणमानं पुनगशिरगोत्रस्य हरिनाथनां च परमेश्वराणां च वेङ्कटहर्षितानां च लोहितश्री वेङ्कट अभिरामं सहगुणमानं मंचिरेड्डिगोत्रस्य नरसिंहनां च नवीनानां च विजयकुमाराणां च हेमन्तकुमाराणां च सहगुणमानं अक्षिन्द्रगोत्रस्य शङ्करनां च पद्मानां च नवीनां सहगुणमानं कौण्डिन्यगोत्रस्य पल्लवेन च चिन्मग्नां च शत्रुघ्नां च वासवेनां च सतीशां च ऋत्विजानां च तरुणानां च हर्षनां च हरिनां च सहगुणमानं कौण्डिन्यगोत्रस्य प्रतापनां च रुक्मिणीनां च शशाङ्कानां च रम्यानां च चतुर्वेदनां च हेमदुर्गसुन्दरीनां सहगुणमानं शिवगोत्रस्य गङ्गाधरनां च माधवीनां च साईशयानां सहगुणमानं कौण्डिन्यगोत्रस्य पारिजातानां च वेङ्कटेशानां च मन्दिरानां च लक्ष्मीप्रसन्नानां सहगुणमानं भिक्षुमहेश्वरस्य सत्यनारायणां च उमादेवीनां च वरुणकुमाराणां च विद्यानां च अद्यानां च युवानां च सहगुणमानं कौण्डिन्यमहेश्वरस्य प्रकाशां च चन्द्रकरां च विष्णुवर्धनां च वैरणेश्वरसहस्राणां च सहगुणमानं सहगुणमानं